रुद्राय ॐ नमस्ते रुद्रमन्यवभूतोऽधीश्वरे नमः नमस्ते शिवातनूरघोरा पापकाशिनी तयानुस्तनुवाशन्तमया गिरिशन्ताभिचाकशी यामिषुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुर्माहिगुंसे पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्चावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहीगश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशाखं हेळयीमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृळयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो नमः प्रमुञ्च धन्वनस्तमभयोराग्नियोज्याम् याश्च ते हस्त इषवः पराता भगवोपा अवदत्यधनुस्त्वगं सहस्राक्षशतेषु ते निशीर्यशल्यानां मुखा शिवो नः सुमना भव विजङ्घनः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः या देहेतिर्मेढुष्टमहस्ते बभूव ते धनुः तया स्वान् विश्वतस्तमयक्ष्मया परिद्भुजा नमस्ते अस्त्वायुधायानाथताय कृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्मने परिते धन्मनो हेतिरस्मान् वृणक्तु विश्वतः अथो यक्षुतिस्तवारे अस्मन्निधेहितम् शम्भवे नमः नमस्ते अस्तु भगवने विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय शिवाय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय कृषीमते पतीनां पतये नमो नमो बभ्रुषाय व्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः स्तूताय हञ्जाय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भून्ते वारिजाय कक्षाणां पतये नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिनः व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिणैषधिमते दस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः स्त्रिकाभिभ्यो जिगागं सद्भ्यो मुष्णतां पतये नमो नमो मध्यो नक्तञ्चरभ्यः प्रकृन्तानां पतये नमो नमः कृष्णेशिने गिरिचराय कुलुञ्चानां पतये नमो नमः युष्मद्भ्यो धन्वाविभ्यश्च वो नमो नमः तन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयच्छभ्यो विश्रुतभ्यश्च वो नमो नमो सद्भ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः सपद्भ्यो जाग्रत्
सप्तभ्यश्च वो नमो नमस्तिष्ठभ्यो धावभ्यश्च वो नमो नमः समाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमो व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः शुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः स्तभ्यो रथकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषभ्यो दन्दकभ्यश्च वो नमो नमः प्रणयभ्यश्च वो नमो नमः श्रभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शशिकण्ठाय च नमः प्रवर्तिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविष्टाय च नमो नीलुष्टमाय चेषुमते च नमो सरस्वाय च वामनाय च नमो बृहते च वंशीयसे च नमो दुधाय च समृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवेचाधिराय च नमः शीघ्रियाय च शीभ्याय च नमः भूम्याय च वत्सन्याय च नमः श्लोकस्याय च द्वेप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पतल्भाय च नमो हिरण्याय च बुद्धियाय च नमः सोभ्याय च पृथिव्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वज्ञाय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च परिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च अभिन्लते च नमो वर्मिणे च वरूधिने च नमो भिन्ने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो रुद्राय च हनन्याय च नमो विष्णवे च प्रवशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च शुधिमते च नमस्ते श्लेषवे च युधिने च नमः स्वाहिताय च नमस्मरे च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नेप्याय च नमः स्तूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च वेश्म्याय च नमो वास्तव्याय च वास्तुपाय च ॐ नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्ते च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः शेत्याय च कोल्याय च नमः पार्याय च भार्याय च नमः प्रकरणाय चोत्तरणाय च नमः आचार्याय च लाद्याय च नमः षष्ट्याय च धेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः इरिण्याय च प्रबध्याय च नमः किंशिलाय च क्षेणाय च नमः कपर्दिने च युक्तकेशाय च नमः ओष्ट्याय च गृह्याय च नमः तल्प्याय च गेह्याय च नमः काट्याय च परेष्ठाय च नमो वैयाय च दिभेष्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय लोलप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पकुरमाणाय च विघ्नते च नमः आख्यदते च प्रख्यदते च नमो वक्किरिकेभ्यो देवानागमृतयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आनीवत्केभ्यः एते सहस्रमैलम्बाशामृत्यो मत्यायन्तरे तान् यज्ञस्य मायया सुर्भानमयामहे मृत्युवे स्वाहा मृत्युवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि सदा